ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे त्रयस्त्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयस्त्रिंशे पाठे आदौ तावत् प्रेष्यभ्रुवोर्हविषो देवतासम्प्रदाने इत्यत्र अस्माभिः विमर्शः कृतः यत् तत्र प्रकृते वस्तुतः छागादीनां चर्मणः वस्त्रखण्डतुल्यं यद्भवति, मांसविशेषः तस्य अग्नौ समर्पणं क्रियते, अथवा छागस्य इदं छागं तत् क्षीरं दुग्धं तस्य वपायाः मेधसः समर्पणं क्रियते वा इति मतभेदेन तत्र अस्माभिः विविधैः शास्त्रैः प्रमाणैः गतपाठे अत्र श्रुतं। ततः उदाहरणान्तरमपि भवति ब्रू धातोः योगे। अतः छागस्य अग्नये छागस्य हविषो वपायाः मेधसः अनुब्रूहि इति उदाहरणान्तरमपि भवति। प्रत्युदाहरणानि कानिचन व्याख्यात्रा अत्र दर्शितानि। तदनन्तरम् अग्रे सूत्रमस्माभिः पठितं कृत्वोर्थप्रयोगे कालेधिकरणे इति। अस्य सूत्रस्य अर्थः दृष्टः यत् कृत्वोर्थानां प्रयोगे कालवाचिन्यधिकरणे शेषे षष्ठी स्यात् इति। पञ्चकृत्वः अह्नः भोजनं, द्विः अह्नः भोजनम् इति उदाहरणद्वयमत्र दृष्टं। ततः प्रत्युदाहरणं तु द्विः अहनि अध्ययनम् इति पठितं। ततः कर्तृकर्मणोः कृति इति सूत्रम् अस्माभिः पठितम्। अत्रैव च विचाराः क्रियमाणाः अपि सन्ति। कृद्योगे कर्ता यः भवति अथवा कर्म यद्भवति तत्र षष्ठी विभक्तिः भवति इति अर्थः पठितः। तत्र कर्तरिषष्ठ्याः उदाहरणं कृष्णस्य कृतिः इति दृष्टं, यतोहि कृति इति कृदन्तेन योगः वर्तते। ततः जगतः कर्ता कृष्णः इति इत्यत्र जगत् इति कर्म, अतः तस्मिन् कर्मणि षष्ठी विभक्तिः भवति। तत्रैव वार्तिकम् एकं पठितं, गुणकर्मणि वेश्यते इति। गौणकर्मणि तु विकल्पेन, यदि कृता योगः भवति तर्हि गौणकर्म यद्भवति तत्र विकल्पेन षष्ठी विभक्तिः इष्यते इति अर्थः दृष्टः। तत्र नेता अश्वस्य सृग्नस्य सृग्नं वा इति उदाहरणं दृष्टम्। अस्मिन् उदाहरणे वाक्यद्वयं कथं सम्भवति इत्यपि दृष्टं। नेता अश्वस्य सृग्नस्य इति एकं वाक्यं, नेता अश्वस्य सृग्नम् इति च वाक्यान्तरं भवति। ततः कृति किं तद्धिते मा भूत् इति अग्रे अस्माभिः पठितम्। इति पठनीयमस्ति अधुना। कृति किं नाम कृति इति कुतः उक्तं, तत्र प्रश्ने महत् किञ्चन स्वारस्यं वर्तते। तत् स्वारस्यम् अस्माभिः गते पाठे श्रुतं। तदेव एकवारं वयम् इतोपि संस्मृत्य पुनः पठित्वा अग्रे गमिष्यामः। तत्र उक्तं व्याख्यात्र स्यादेतत् कृति इति व्यर्थं न च तिङ् व्यावृत्त्यर्थं तदिति वाच्यम् ओदनं पचतीत्यादौ न लोकाव्यनिष्ठाखलर्थत्वनाम् इति लादेशयोगे षष्ठीनिषेधादेव षष्ठ्यभावसिद्धेः शतेन क्रीतः शत्योश्व इत्यादौ तु तद्धित यत् प्रत्यया विहितत्वादेव अश्वादेः षष्ठी न भविष्यति
न च देवदत्तं हिरुक् इत्यादौ हिरुगाद्यव्यय बोध्यवर्जनादिक्रियां प्रति कर्मत्वात् अनेन षष्ठी संख्या न लोकाव्यनिष्ठाकर्तॄणामिति निषेधात्। शेषत्वविवक्षायां तु षष्ठ्यत्र इष्यते एव। एवञ्च परिशेषात् कृद्योगे एव इयं षष्ठी पर्यवस्यति इति किं कृद्ग्रहणेन इति पृच्छति। नाम विधानान्तराणि सन्ति। यदि कर्तृकर्मणोः इत्येव उच्यते तर्हि कृदन्तं कृतं वा वर्जयित्वा तिङन्तं वा अन्यत् तद्धितान्तं वा भवति। तद्योगेऽपि षष्ठी यदि क्वापि प्राप्यमाणा वर्तते तस्याः षष्ठ्याः कर्तृकर्मणोः नाम कर्तृकर्मणोः इत्येतावतैव सूत्रेण या षष्ठी प्राप्यमाणा भवति तस्याः षष्ठ्याः निवारणोपायाः सन्ति एव। अतः कर्तृकर्मणोः इति एतावती एव सूत्रिते आहत्य कृद्योगषष्ठी एव एषा इति परिशेषात् अयमेव अर्थः अत्र लब्धो भवति। कृतीति ग्रहणं न कर्तव्यम्। अतः कृतिग्रहणं कुतः किमर्थं कृतम् इति अत्र उक्तम्। एतावान् पूर्वपक्षः अस्माभिः व्याख्यायां श्रुतः अथवा प्रश्नस्य अभिप्रायः अत्र अस्माभिः श्रुतः। अस्य समाधानं तु तद्धिते मा भूत् इति यदुक्तम् उदाहरणं च यद्दत्तं कृतपूर्वीकटं तत्तु अस्माभिः इदानीम् अग्रे पठनीयमस्ति। इत्येतावान् विशेषः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे कारकप्रकरणस्यास्य 33 पाठः सम्पन्नः अभूत्। अधुना तावत् कारकप्रकरणस्यास्य अस्माकं क्रमे 34 पाठः आरब्धो भवति। तत्र व्याख्यातारम् अनुसरामः। कृति किमिति अग्रे कथयति। उत्तरमाह तद्धित इति तद्धिते मा भूत् इत्युक्तं खलु। कथयति तस्य अर्थं कथयति। तद्धितयोगे षष्ठी निवृत्त्यर्थम् इति यावत् इति। तद्धितप्रत्यययोगे षष्ठी विभक्तिः न भवतु इत्येतदर्थं कृतीति ग्रहणं कृतं वर्तते। परन्तु मध्ये उक्तं खलु प्रश्नकरणे पूर्वपक्षिणा तर्काः प्रदत्ताः खलु। तत्र किमुक्तं शतेन क्रियतः शत्यः अश्वः इत्यादौ तु तद्धितप्रत्यय अभिहितत्वादेव अश्वादेः षष्ठी न भविष्यति इत्युच्यते। तर्हि पुनः अधुना उच्यते यत् तद्धितयोगे षष्ठीनिवृत्त्यर्थम् इति यावत्। कथमेवम् इति चेत् अग्रिमविवरणेन इदं स्फुटीभविष्यति। अर्थात् तद्धितप्रत्ययान्तयोगे क्वचित्तु वारणं कर्तुं शक्यते षष्ठ्याः अभिहितत्वात् षष्ठी न भवति। यतोहि अनभिहिते एव एषा षष्ठी अपि भवति इति अस्ति। अनभिहिते कर्तरि अनभिहिते कर्मणि एव एषा षष्ठी विभक्तिः भवति। तर्हि अस्माभिः अग्रे ज्ञास्यते नाम क्वचित् अभिहितत्वात् षष्ठी विभक्तिः न भवति कर्तुः वा कर्मणो वा। परन्तु क्वचित् सर्वत्र तादृशी तद्धितयोगे सर्वत्र तादृशी स्थितिः न भवति। तद्धितयोगे क्वचित् अनभिहितत्वमपि भवति। तत्र षष्ठी विभक्तिः कर्तृकर्मणोः इत्येतावती एव सूत्रिते प्राप्ता न यथा स्यात्। तदर्थं तत्र कृति इति ग्रहणं कर्तव्यं। तादृशं स्थलं किं तत्तु अग्रे अचिरेण पठ्यते। तच्च अस्ति कथयति व्याख्याता कृतपूर्वीकटमिति मूले अस्ति। कृतपूर्वीकटम् इत्यस्ति। अत्र अधुना चर्चा करिष्यते। कृतपूर्वीकटम् इत्यत्र षष्ठी विभक्तिः प्रवृत्ता न स्यात्। कथञ्च अत्र कः च अत्र तद्धितप्रत्ययः वर्तते। कथञ्च अत्र द्वितीया विभक्तिः प्राप्यमाणा भवति। तदस्माभिः अग्रिमेण विवरणेन
अत्र श्रोतव्यं वर्तते। समीचीनं। ततः कटः पूर्वं कृतः अनेन इति लौकिकविग्रहः उच्यते। कस्य? कृतपूर्वी इत्येतस्य। अपि च कटम् इत्यत्र पश्यन्तु, कटम् इत्यत्र का विभक्तिः अस्ति? द्वितीया अस्ति। कटः अत्र कर्मरूपः, अतः कर्मणि द्वितीया विभक्तिः वर्तते। अत्र षष्ठी न स्यात्, कृतपूर्वी कटस्य इत्येवं षष्ठी न स्यात् इति कश्चन विशेषः उच्यमानः वर्तते। तत् कथं प्राप्नोति, नाम षष्ठी कथं प्राप्नोति इति वयम् अधुना ज्ञास्यामः। कथयति, लौकिकविग्रहः उक्तः। किं? कटः पूर्वं कृतः अनेन इति लौकिकविग्रहः। कथयति तत्र पूर्वम् इति क्रियाविशेषणं, सुप्सुपा समासः, सम्यक्, कृतपूर्व इत्यनयोः समासः भवति। कथयति अनेन इत्यनुवृत्तौ श्राद्धमनेन भुक्तमेढनौ ततः अनेन इति अनुवर्तते। क्व? तद्धितेषु। अधिकस्पष्टता भवद्भिः अपेक्षिता चेत् अत्रत्या अष्टाध्यायी उद्घाटयितुं शक्या। श्राद्धमनेन भुक्तमेढनौ इति कथयति अनेन इत्यनुवृत्तौ कृतपूर्वशब्दात् पूर्वादिनिः सपूर्वाच्च इति इनि प्रत्ययस्तद्धितः। एतैः सूत्रैः इनि प्रत्ययः तद्धितः भवति। कस्मात्? कृतपूर्व कृत अपि च पूर्व इत्यत्र केवलसमासः भवति सः सुपा इत्यनेन अथवा सुप्सुपा इत्यनेन विधीयते। सुप्सुपा नाम सः सुपा इत्यत्र सुपामन्त्रजपराङ्गवत्स्वर इत्यतः सुप् इत्यस्य अनुवृत्तिः आयाति, अतः सः सुपा इत्येतस्य एव व्यवहारः सुप्सुपा इत्युच्यते। तत्सर्वमग्रे समासेषु स्फुटीभविष्यति। सम्यक्। कथयति इति इनि प्रत्ययस्तद्धितः। कथयति तत्र करोति क्रियापेक्षया कटस्य कर्मत्वात् अनेन षष्ठी प्राप्तौ। एवं खलु? करोति इत्यस्याः क्रियायाः अपेक्षया कटः यत् वर्तते तस्य कर्मत्वं भवति। एवं खलु? कटस्य कर्मत्वात् अनेन षष्ठी प्राप्तु। अपि च करोति क्रिया क्व वर्तते? पूर्वं कृतः अनेन इत्यत्र कृतः इति क्तान्तं यत्पदं वर्तते खलु, तत्र करोति क्रिया वर्तते, अर्थात् करणक्रिया वर्तते। तत्र कृ इति धातुः वर्तते, डुक्रिय करणे इति अर्थः भवति। करोति क्रिया नाम करणार्थः इति भावः। सम्यक्। अतः अत्र अतीव अवधानेन श्रोतव्यं। तत्र करोति क्रियापेक्षया कटस्य कर्मत्वात् अनेन षष्ठी प्राप्तौ। कटस्य कर्मत्वं भवति, अतः अनेन केन? यदि कर्तृकर्मणोः इत्येतावदेव सूत्रं वर्तते, तथा चेत् कृतपूर्विकटस्य इति स्यात्। षष्ठी प्राप्तौ तद्धितयोगान् न भवति इति। नाम तत्र तद्धितप्रत्ययः वर्तते। कः? इनि प्रत्ययः वर्तते, वा न वा? तद्धितयोगात् न भवति। नाम तद्धितयोगे सति अपि तत्र षष्ठीविभक्तिः, कर्मणि षष्ठीविभक्तिः, कटः अत्र कर्मभूतः वर्तते, तस्मिन् कर्मणि षष्ठीविभक्तिः यथा न स्यात्, तदर्थं तत्र कृति इति ग्रहणं कृतं वर्तते इति भावः। सम्यक्। इति एतावता वस्तुतः अत्र सिद्धान्तः उक्तः भवति। नाम किमर्थं कृतग्रहणं कृतं वर्तते तदर्थम् इदम् उक्तं भवति। इदानीम् इतः अग्रे केचन अन्येपि विचाराः, काश्चन स्पष्टताः क्रियमाणाः वर्तन्ते। तान् विचारान् वयं यथामति शृणुमः, यथामति पठामः। सम्यक् भवतु। कथयति अग्रे, ननु इत्यतः पठनीयं। ननु कृतः कटः पूर्वम् अनेन इति विग्रहे कृतशब्दस्य पूर्वशब्देन समासो न सम्भवति। तदेव केचन पूर्वपक्षाः सन्ति, समासापत्तिः। कुतः?
कृतशब्दस्य कटशब्दापेक्षत्वेन सामर्थ्यविरहात्, नाम सामर्थ्यमत्र नास्ति भोः। अत एव तद्धित इनि प्रत्ययोऽपि दुर्लभः, नाम तद्धित इनि प्रत्ययोऽपि अत्र न भवति। किञ्च कृतः इति क्तप्रत्ययेन कटस्य कर्मणः अभिहितत्वेन ततः षष्ठ्याः प्राप्तिरेव नास्ति, किं तन्निवृत्त्यर्थेन कृदग्रहणेन एवं खलु इति पृच्छ्यते। अग्रे पुनः कथयति, क्तप्रत्ययेन कृता अभिहितत्वात् कटाद्वितीयापि दुर्लभा इति चेत् मैवं, नाम एवं रीत्यादि भवता पूर्वपक्षः उपस्थाप्यते, तथा न शङ्कनीयं। तत्र उच्यते समाधानानि। कृत अम् पूर्व अम् इति अलौकिकविग्रहवाक्ये कटस्य असन्निहिततया कर्मत्वेन अन्वय असम्भवेन क्रियधातोः तदानीम् अकर्मकतया कर्मणि क्तप्रत्ययस्य असम्भवे सति नपुंसके भावे क्तः इति भावे क्तप्रत्यये कृते सति कृतशब्दस्य कटशब्दसापेक्षत्वाभावात् समासतद्धितौ निर्बाधौ इति युक्त्या अत्र समासः तद्धितप्रत्ययश्च प्रत्यपाति। कथयति, ततश्च कृतपूर्वी इति तद्धितान्तस्य पूर्वं कृतवान् इत्यर्थः पर्यवस्यति। किं कृतवान् इति कर्मजिज्ञासायां कटं कृतवान् इत्यन्वयति, कटम् इत्यन्वयति। गुणभूतया अपि क्रियया कारकसम्बन्धस्य कटं कृतवान् इत्यादौ दर्शनात् तच्च कर्मत्वं न क्तप्रत्ययेन अभिहितं तस्य भावे विधानात्, नापि इनि प्रत्ययेन तस्य कर्तृविधानात्। तथा च असति कृदग्रहणे षष्ठी स्यात्, तन्निवृत्त्यर्थं कृदग्रहणमिति भाष्ये स्पष्टम् अस्ति भोः इति पूर्वपक्षिणः कृते उच्यते। अग्रे कथयति, न च निष्ठायोगे निषेधादेव अत्र षष्ठी न भविष्यति। निष्ठायोग नाम केन न लोकाव्ये निष्ठा खलर्थत्प्रणाम्, यतोहि क्तप्रत्ययस्य निष्ठा इति संज्ञा भवति खलु। अतः तेनैव नाम निषेधादेव अत्र षष्ठी न भविष्यति इति वाच्यं। कुतः कथयति, नपुंसके क्ते भावे षष्ठ्याः उपसङ्ख्यानम् इति क्तस्य च वर्तमाने इति सूत्रस्थवार्तिकेन निष्ठायोगे षष्ठी निषेधस्य अत्र अप्रसक्तेः, भाष्ये तद्वार्तिकं वर्तते सम्यक्। तथा च षष्ठ्यभावे उक्तरीत्या अनभिहितत्वात् द्वितीया सुलभैव। न च कृतेऽपि कृतग्रहणे षष्ठी दुर्वारा, कृतेति क्तप्रत्ययात्मकृद्योगस्य सत्त्वादिति वाच्यं। कृतग्रहणसामर्थ्येन भाष्योदाहरणेन च वृत्त्यन्तर्भावानापन्नकृद्योगस्य विवक्षितत्वात्। प्रकृते च कृतेत्यस्य तद्धितवृत्त्यन्तर्भूतत्वान्न तद्योगः षष्ठीनिमित्तं। न चैवं सति ओदनस्य पाचकग्रहणमित्यादौ षष्ठी न स्यात् वृत्त्यन्तर्भूतकृद्योगाभावात्, नाम यथा कृतपूर्विकटमित्यत्र वर्तते। तथा च ओदनं पाचकतमः ओदनं पाचकग्रहणम् इति द्वितीयैव स्यादिति वाच्यम् इष्टापत्तेः। अतः एव मधुबधिकारे प्रज्ञाशर्धार्चाभ्योणः इत्यत्र प्राज्ञो व्याकरणमित्युदाहरिष्यते मूलकृता अग्रे तद्धितेषु। न चैवं घटः क्रियते इत्यत्रापि कर्मणो विवक्षाभावम् आश्रित्य भावलकारे सति अनन्तरं घटस्य कर्मत्वेन अन्वयसम्भवात् अनभिहितत्वात् द्वितीया दुर्वारा इति वाच्यं वैषम्यात्। कृतपूर्वीत्यत्र हि अलौकिकविग्रहदशायां कटशब्दस्य असन्निधानात् कर्मणो विवक्षा न सम्भवति इति भावे क्तप्रत्ययः इति युक्तम् आश्रयितुं। क्रियते इत्यत्र तु न सम्भवत्येव अविवक्षा। कृत्तद्धितसमासैकशेषजनाद्यन्तधातुरूपपञ्चकानन्तर्भूतत्वेन वृत्तिशून्यतया विग्रहाभावात्। तथा च वृत्तिविषये एव अयं व्युत्पत्तिप्रकार इति प्राचीनमतानुसारी पन्थाः। शब्देन्दुशेखरे तु ओदनं पाचकतम इत्यादौ द्वितीया असाधुरेव षष्ठ्येव साधुरिति प्रपञ्चितम्। विस्तरभयां नेह तल्लिख्यते।
अस्तु, शेखरस्थः अपि कश्चन विचारः अत्र उक्तः, अग्रे कथयति कञ्चन विचारं। ननु भट्टिकाव्ये ददैर्दुःखस्य मादृभ्यो धायैरामोदमुत्तमं लिम्पैरिव तनोर्वातैश्चेतयः स्याज्ज्वरो न कः इति श्लोकोऽस्ति। तस्य अन्वयमुखेन व्याख्यानं करोति व्याख्याता। श्रीरामस्य विरहार्थस्य वाक्यमेतत्। अत्र दुःखस्य इति तनोः इति च कर्मणि षष्ठी श्लोके। दुःखस्य तनोः, श्लोकस्य पूर्वार्धे दुःखस्य इति वर्तते, उत्तरार्धे तनोः इति वर्तते। सम्यक्। मादृग्भ्यो दुःखस्य दुःखं ददैर्दद्भिः पुष्पादीनाम् आमोदं परिमलं धायैः पोषकैः तनोः, अर्थात् तनुं शरीरं लिम्पद्भिः कः चेतयः प्राणी ज्वरः ज्वलन्निव न स्यादित्यर्थः इति श्लोकस्य अर्थः उक्तः। कथयति अत्र आमोदस्य उत्तमस्य इति कर्मणि षष्ठ्या भाव्यं। श्लोके उक्तमस्ति खलु आमोदम् उत्तमम् इत्युक्तं खलु, तत्र कथं द्वितीया, तत्र कर्मणि षष्ठ्या भाव्यं। कथयति धायशब्दस्य पोषकार्थत्वात् धायधातोः ददाधात्योर्नः इति णप्रत्ययात्मककृदन्तत्वात् इति चेत् नाम अत्र शङ्का एषा अस्ति, आमोदम् उत्तमम् इति एतद्वये अपि कर्मणि षष्ठी भवेत्। यतोहि धायैः, धायशब्दः तत्र कृदन्तः वर्तते, णप्रत्ययान्तः वर्तते, ददाधात्योर्णः इत्यनेन णप्रत्ययः तत्र उच्यते। अतः कथयति चेत् न कथयति उत्तमम् आमोदं पुष्पादीनां गृहीत्वा दुःखस्य पोषकैः इत्येवं गृहीत्वा इत्यध्याहृत्य तद्योगे द्वितीयायाः उपपत्तेः, नाम अध्याहारविशेषेण अत्र द्वितीया विभक्तिः साधिता वर्तते इति कश्चन विशेषः। तर्हि मित्राणि, अत्र ये उक्ताः प्रौढः विचाराः तेषां ज्ञानाय तद्धितज्ञानमपि अपेक्षितं भवति। भाष्यस्थाः शेखरस्थाः अपि अत्र केचन विचाराः उक्ताः वर्तन्ते। तदा पूर्वपक्षस्य स्वारस्यम्, उत्तरपक्षत्वेन तस्य समाधानमपि स्पष्टः अस्माभिः कर्तुं शक्यः। प्रतिपङ्क्ति यदि सूक्ष्मतया अत्र चिन्तनं कुर्मः तर्हि निश्चयेन अत्र अवगमनं भवत्येव, क्लेशो न भवति। परन्तु सद्यः इमे विचाराः उद्ग्रन्थस्थाः सन्ति, अवगमनपथे नायान्ति, अथवा एतेषाम् अवगमनाय अन्येपि विषयाः अस्माभिः पठनीयाः सन्ति इति भाति यदि, तर्हि भवन्तः अग्रिमाणि प्रकरणानि पठित्वा अपि पुनः अत्रत्यान् विचारान् द्रष्टुं शक्नुवन्ति एव। मूले तु कृतग्रहणं स्पष्टतया उक्तमेव अस्ति। तद्धित कृतपूर्वीकटम् इत्यत्र तद्धितप्रत्यये सति कर्मणि षष्ठ्याः व्यावृत्त्यर्थम् इति। तच्च कथं तद्युक्त्या प्रतिपादितमेव इति कश्चन विशेषः कर्तृकर्मणोः कृते इति सूत्रस्थः भवति। समीचीनम्। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते उभयप्राप्तौ कर्मणि इत्यस्ति। तत्र उभयप्राप्तौ इति सप्तमी विभक्तेः एकवचनं भवति। कर्मणि इति चापि सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र अनभिहिते इति अधिकारस्य अनुवर्तनं भवति। षष्ठी शेषे इत्यतः षष्ठी इत्यनुवर्तते। कर्तृकर्मणोः कृति इत्यतः कृति इति च अनुवर्तते। किं कथयति व्याख्याता इति पश्यामः। पूर्वसूत्रात् कृति इत्यनुवर्तते, कर्तृकर्मणोः कृति इत्यतः। अस्तु, तदुक्तमेव। उभयप्राप्तौ इत्यत्र बहुव्रीहिः इत्यत्र बहुव्रीहिः वर्तते, नाम उभयोः प्राप्तिः यस्मिन्। तथा उभयप्राप्तौ इति बहुव्रीहिः इत्युच्यते खलु। अन्यपदार्थः कृत वर्तते। उभयोः प्राप्तिः यस्मिन्
सति इति वा अध्याहार्यं। सः उभयप्राप्तिः, तस्मिन् उभयप्राप्तौ बहुव्रीहिकारणात् कृत् कृत् इति पुंसि व्यवह्रियते खलु अस्माभिः, प्रत्ययविशेषः इति कृत्वा। तसः कृत् उभयप्राप्तिः वर्तते, तादृश उभयप्राप्तौ कृति इति भावः। सम्यक्। सप्तमी विभक्ति कर्मणि इत्यत्रापि सप्तमी विभक्ति भवति। कथयति तदाह उभयोः प्राप्तिर्यस्मिन् कृति, पश्यन्तु सूत्रार्थं पश्यन्तु, उभयोः प्राप्तिः यस्मिन् कृति नाम यस्मिन् कृति सति, यस्मिन् कृत् प्रत्यये सति, तत्र कर्मण्येव षष्ठी स्यात्। नाम उभयप्राप्तु नाम कथयति व्याख्याता एकस्मिन् कृति नाम कृतप्रत्ययः एक एव अथवा कृदन्तः एक एव, उभयोः एकस्मिन् कृति उभयोः कर्तृकर्मणोः षष्ठी प्रसक्तौ, एवं खलु। कर्मण्येव षष्ठी स्यात् इति, कर्मणि एव षष्ठी विभक्तिः भवति, न तु कर्तरि इति यावत्। कर्तरि तु षष्ठी विभक्तिः न भवति इति तत्र उच्यते। सम्यक्। इति अस्ति कश्चन विशेषः अत्र। अतः उदाहरणे इतोपि स्पष्टता भविष्यति। कर्तरि अपि प्राप्ता कर्मणि अपि प्राप्ता, तर्हि कर्मणि एव षष्ठी भवति, कर्तरि तु न भवति इति भावः। कर्तरि यथा यथं प्रथमा विभक्तिः एव भवति। आश्चर्य इति उदाहरणम् अवलोक्यतम्। आश्चर्यो गवान् दोहो गोपेन, एवं खलु। कोऽर्थः? अगोपकर्तृकः गोक्रमकः यः दोहः सः अद्भुतः इत्यर्थः। इदानीं यदि तु गोपः अस्ति, यः गां पालयति रक्षति, तस्य तु अभ्यासः भवति, सः तु गवां दोहम् अथवा दोहनक्रियाम् अनायासेन एव करोति, यतोहि तस्य दैनिकं कर्म बाल्यात् तेन कृतं। परन्तु यः गोपः नास्ति, अगोपः वर्तते वा न वा, यः गोप एव नास्ति, सः तु तत्र नाम कथं वा गोदोहं कुर्यात्, अतः आश्चर्यः वर्तते, अद्भुतविषयः एषः। तर्हि अत्र पश्यन्तु, तत्र मूले उदाहरणमेव भवतु। पश्यन्तु व्याख्यां प्रति पुनः गच्छामः। कृदन्तशब्दः कः? दोह इति अस्ति, एवं खलु। तत्र दुह् इति धातोः, दुह् प्रपूर्ण इति धातोः भावे घञ् प्रत्ययः भवति, कथयिष्यति अग्रे व्याख्याता। अतः कृदन्तत्वं तस्य वर्तते। कर्ता कः वर्तते? अगोपः वर्तते। कर्मभूताः काः वर्तन्ते? गावः वर्तन्ते। अतः अत्र कर्ता अपि अस्ति, कर्मभूताः गावः अपि वर्तन्ते। अतः उभयप्राप्तौ नाम कर्तृकर्मणोः कृति इत्यनेन कर्तरि अपि कर्मणि अपि षष्ठीविभक्तिः प्राप्ता। तथा चेत् गवां दोहः अगोपस्य एवं भवति स्म वाक्यं, तत्तु अनिष्टम्। अतः उभयप्राप्तौ कृति सति कर्मण्येव षष्ठीविभक्तिः भवतु, कर्तरि षष्ठीविभक्तिः न भवतु इति तत्र गवाम् इत्यत्र एव षष्ठीविभक्तिः भवति, अगोपेन इत्यत्र तु षष्ठीः न भवति, तस्य अनुक्तत्वात् कर्तृकर्णयोस्तृतीया इत्यनेन तृतीया विभक्तिः भवति इति। एवं खलु। अधुना व्याख्यातारं पश्यामः किं कथयति उभयोः प्राप्तौ इति षष्ठीसमासाश्रयणे तु यदि उभयोः प्राप्तौ इत्येवं रीत्या षष्ठी उच्येत, अस्माभिः कः उक्तः? बहुव्रीहिः उक्तः। यदि षष्ठी उच्यते उभयोः प्राप्तौ,
कथयति ओदनस्य पाकः ब्राह्मणानां च प्रादुर्भावः इति किञ्चन वाक्यं। तर्हि अर्थभेदः अपि भवति खलु। उभयोः प्राप्तौ, उभयोः नाम कर्तरि कर्मणि च प्राप्तौ, कस्याः षष्ठ्याः प्राप्तौ, एवं रीत्या षष्ठीसमासः उच्यते। तर्हि तु ओदनस्य पाकः ब्राह्मणानां च प्रादुर्भावः इत्यत्रापि कर्मण्येव षष्ठी स्यात् न तु कर्तरि। ओदनः कर्मभूतः, ब्राह्मणाः कर्तृभूताः। पाकः इति कृदन्तः, घञ् इति कृत् प्रत्ययः भवति, कृदन्तः। अतः किं कथयति, कर्मणि एव षष्ठी स्यात्, कर्तरि तु न स्यात्। तर्हि ओदनस्य पाकः ब्राह्मणाः च प्रादुर्भावः इति अनिष्टं रूपं स्यात् इति भावः। सम्यक् कथयति, बहुव्रीह्याश्रयणे तु एकस्य एव कृतः निमित्तत्व अलाभात् भिन्नक्रियानिरूपितकर्तृकर्मणोः षष्ठी प्राप्तौ नायन्नियमिति फलति इति। अत्र पश्यन्तु, एकस्य एव कृतः निमित्तत्वलाभः, नाम एकः एव तत्र कृत् अपेक्षितः। अस्मिन् वाक्ये कृतद्वयं वर्तते। किं तत्र ब्राह्मणस्य पाकः इति कृदन्तः, प्रादुर्भावः इत्यपि कृदन्तः। प्रादुर्भू इति भू धातोः घञ् प्रत्ययः सति तत्र प्रादुर्भावः इति सिद्ध्यति। आहत्य यत्र कृद्वयं वर्तते तर्हि तत्र स्वस्वसम्बन्धमादाय विभक्तिनिर्णयः कर्तव्यः। अतः अत्र कर्तृकर्मणोः कृति इत्यनेन पाकः इति कृदन्तयोगे ओदनस्य इत्यत्र षष्ठी, प्रादुर्भाव इति कृदन्तयोगे ब्राह्मणानाम् इति षष्ठी इति भावः। परन्तु अत्र यदि षष्ठ्याश्रयणं क्रियते तर्हि कृद्वयं वर्तते चेदपि तत्र उभयप्राप्तौ कर्मणि सत्येव, कर्मणि एव षष्ठी विभक्तिः स्यात्, न तु कर्तरि अपि स्यात् इति भावः। अतः सैषा अनिष्टता यथा न प्रसरेत तदर्थं प्रकृते बहुव्रीहिः आश्रीयते। एवं खलु। बहुव्रीह्याश्रयणेन तु एकस्मिन् कृति सति तत्र एकेन कृता एव अस्माभिः सम्बन्धं पुरस्कृत्य निर्णयः कर्तव्यः भवति। सम्यक् इति कश्चन विशेषः अत्र वर्तते। इदानीम् अत्र किञ्चन वार्तिकम् अस्ति, तद्वार्तिकम् अस्माभिः पठनीयं वर्तते। वार्तिकं भवति, व्याख्याता इङ्गितं करोति, स्त्रीप्रत्ययोरिति मूले पश्यामः। स्त्रीप्रत्यययोरकाकारयोर्नायन्नियमः इत्यस्ति। तत्र स्त्रीप्रत्यययोः इति प्रथमा विभक्तिः नैव, षष्ठी विभक्तिः द्विवचनान्तं भवति। अकाकारयोः न विद्यते ककारः, ययोः तौ अकाकारौ तयोः अकाकारयोः न एवं न अकाकारयोः इत्युक्तं खलु, अककार इति, एवं खलु। नाम अकश्च अकारश्च एवं विग्रहः कर्तव्यः अत्र। अकश्च अकारश्च अकाकारौ तयोः अकाकारयोः न अकाकारयोः अकाकारयोः, एवं खलु। नाम तादृशस्त्रीप्रत्ययौ अपेक्षितौ, अथ तादृशः कश्चन स्त्रीप्रत्ययः अपेक्षितः यस्मिन् अक इति न भवेत् अथवा अकारः च न भवेत्। सम्यक्। न अयं नियमः, नाम अयं नियमः तत्र न भवति इति भावः। व्याख्याता कथयन्नस्ति वार्तिकस्य अर्थं पश्यन्तु। वार्तिकमेतत् इति कथयति, ततः स्त्रियाङ्क्तिन् इत्यधिकारविहितयोः, एवं खलु, अकाकारप्रत्यययोः
कृतोः प्रयोगे कर्मणि एव इत्युक्तनियमः नास्ति इत्यर्थः। नाम उभयप्राप्तौ कर्मणि इति यदुक्तं तत्र न भवति इति बहवः उदाहरणेषु इतोपि स्पष्टी भविष्यति। व्याख्याता कथयति कर्तर्यपि षष्ठी भवति इति फलितं। कर्मणि तु भवत्येव, कर्तर्यपि भवति इति भावः। कथयति भेदिकेति मूलप्रश्ने भेदिका बिभित्सा वा रुद्रस्य जगतः वाक्यद्वयमत्र भवति। कथं भेदिका रुद्रस्य जगतः बिभित्सा रुद्रस्य जगतः। कथयति धात्वर्थनिर्देशेन उणुल् नाम भिदधातोः उणुल् भवति। धात्वर्थनिर्देशे नाम धातोः यः अर्थः तन्निर्देशे एव उणुल् प्रत्ययः भवति। एवं खलु। तत्र अग्रे कथयति बिभित्सा रुद्रस्य जगतः नैव अस्तु उदाहरणान्तरमस्ति। भेदिका रुद्रस्य जगतः आदौ अत्रैव चिन्तनं क्रियमाणं वर्तते। नाम रुद्रमाध्यमेन जगतः विनाशः इति भावः। सम्यक्। धात्वर्थनिर्देशे अणुल् तद् अग्रे पठिष्यते कृत्सु। का स्थितिः जाता भिद् उणुल् उणुलः किम् अवशिष्यते भिद् वु अकादेशः भिद् अक टाप् भेद नाम तद् गुणः अपि भवति धातोः भेद अक भेदक कथयति प्रत्ययस्थात् पूर्वं सूत्रं पठितं स्त्रीप्रत्ययप्रकरणे प्रत्ययस्थात् कातपूर्वस्य आदिदाप्यसुभः इत्यनेन इत्थं भवति खलु। भेदिका इति भवति पुनः सुप्रत्ययः हल्ङ्याजनतस्य लोपे सति भेदिका इति रूपं सिद्धं भवति। अग्रे उच्यते बिभित्सा इति कथयति भिदेः सन्नन्तात् अप्रत्ययात् अकारप्रत्ययः टाप् इति सन्नन्त बिदबिद स बिबिद स बिभित्स टापि सति बिभित्सा इति भवति। टाप् प्रत्ययः भवति। तर्हि पश्यन्तु एकत्र कः प्रत्ययः वर्तते अका अर्थात् भूस्थाने अका जातः। बिभित्सा रुद्रस्य जगतः इत्यत्र सन् प्रत्ययः वर्तते तस्मिन्नपि अकारः विद्यमानः वर्तते। अकाकारयोः इत्युक्तं खलु। तत्र कथं विग्रहः उक्तः अकश्च अकारश्च नैव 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 सन्नन्तात् पुनः अप्रत्ययः क्रियते। पश्यन्तु सन्नन्तात् अप्रत्ययः ततः अदन्तत्वात् टाप् प्रत्ययः भवति इति। किमर्थम् अप्रत्ययः अप्रत्ययात् इत्यनेन अप्रत्ययः कुतः क्रियते इति चेत् तत्सर्वम् अग्रे स्फुटीभविष्यति। नाम सन्नन्तात् अप्रत्ययः बिभित्सा बिभित्सा इति भवति खलु। तत्र अभ्यासकार्यादिकं कृत्वा बिभित्सा इति लभ्यते ततः पुनः अ इति प्रत्ययः क्रियते। बिभित्सा इत्यत्र सकारोत्तरवर्ती अकारः गच्छति बिभित्सा इति सिद्ध्यति पुनः अदन्तत्वात् टाप् भवति बिभित्सा इति सिद्ध्यति पुनः सुप्रत्ययः हल्ङ्याजनसोर्लोपः भवति। अतः अप्रत्यययुक्तम् इदम् उदाहरणं वर्तते। अत्र कर्तृकर्मणोः क्षन्तव्यः उभयप्राप्तौ कर्मणि इति न भवति परन्तु कर्तरि अपि कर्मणि अपि षष्ठीविभक्तिः भवति भवत्येव। कर्ता कः वाक्ये रुद्रः कर्म किं जगत् अतः भेदिका बिभित्सा वा रुद्रस्य जगतः इति कर्तरि अपि कर्मणि अपि षष्ठीविभक्तिः भवति। व्याख्याता कथयति अर्थं कथयति रुद्रकर्तृकं जगत्कर्तृकं भेदनं भेदनेच्छा वा इत्यर्थः। भेदनं नाम विनाशविशेषः। भेदनम् इति भेदिका इति भेदनं बिभित्सा इति भेदनेच्छा इति भावः। रुद्रः कर्ता यस्य भेदनस्य जगत्कर्म यस्य भेदनस्य अथवा यस्याः भेदनेच्छायाः रुद्रः कर्ता वर्तते अथवा जगत्कर्म वर्तते इति अर्थः अस्य उदाहरणस्य भवति इति भावः। सम्यक् एवं खलु। अग्रे पुनः अत्र वार्तिकं वर्तते तद्वार्तिकं पश्यामः।
शेषे विभाषा, शेषे इति सप्तम्यन्तं, विभाषा इति प्रथमान्तं भवति। कथयति व्याख्याता, इदमपि वार्तिकं, नाम इदमपि वार्तिकं वर्तते। सम्यक् कथयति, अकाकारप्रत्ययव्यतिरिक्तप्रत्यययोगे उभयप्राप्तौ इति नियमो विकल्प्यते इत्यर्थः। एवं खलु, नाम गतवार्तिके यत् प्रत्ययद्वयस्य परिगणनं कृतं, तत्प्रत्ययद्वयव्यतिरिक्त, नाम तत्प्रत्ययद्वयभिन्नप्रत्यययोगे उभयप्राप्तौ कर्मणि इति यदुच्यते तत्र विकल्पः भवति। कथयति, स्त्रीप्रत्यये इत्येके इति, नाम उक्तो विकल्पः, नाम शेषे विभाषा इति वार्तिकेन यः विकल्पः उच्यमानः वर्तते, सोऽयं विकल्पः स्त्रीप्रत्यययोगे सत्येव भवति इति केचिन् मन्यन्ते इत्यर्थः। उदाह्रियते, विचित्रेति मूले अवलोक्यन्ता, विचित्रा जगतः कृतिः हरेः हरिणा वा इति। एवं खलु, जगतः कृतिः हरेः हरिणा वा, तर्हि अत्र पश्यन्तु, जगत्कर्म वर्तते, कृदन्तं कृति इति वर्तते तिङन्तं, हरिः कर्ता वर्तते, जगतः इत्यत्र इति कर्मणि षष्ठी अपि अस्ति, हरिः इत्यत्र विकल्पेन षष्ठी भवति शेषे विभाषा इत्यनेन। अतः विचित्रा जगतः कृतिः हरेः, विचित्रा जगतः कृतिः हरिणा इति उभयथापि प्रयोगः भवति इत्युच्यते। सम्यक्। अग्रे उच्यते, केचिद् अविशेषेण विभाषाम् इच्छन्ति इति। एवं खलु, केचन तु अत्र अविशेषेण नाम विकल्पम् अविशेषेण इच्छन्ति। कथयति व्याख्याता, विचित्रेति आदौ प्राक्तनोदाहरणस्य अर्थं कथयति, हरिकर्तृका जगत्कर्मिका कर्तृरित्यर्थः। अस्तु, केचिद् अविशेषेण कथयति, अकाकारभिन्नस्त्रीप्रत्यये अस्त्रीप्रत्यये च, नाम स्त्रीप्रत्ययः वा अस्त्रीप्रत्ययः वा यः कोऽपि वा भवतु, च कृति नाम कृदन्तः स्त्रीप्रत्ययः वा भवतु अस्त्रीप्रत्ययः वा भवतु, प्रयुज्यमाने उक्तविकल्पः इत्यर्थः। यथा शब्दानाम् अनुशासनम् आचार्येण आचार्यस्य वा, कथयति आचार्यकर्तृकं शब्दकर्मकम् अनुशासनमित्यर्थः। अनुशासनम् असाधुभ्यो विवेचनं। मूले पश्यन्तु, तत्र शब्दाः कर्मरूपाः, शब्दानाम् अनुशासनम्, एवं खलु, अनुशासनम् इति कृदन्तं वर्तते, ल्युडन्तं, अनु उपसर्गपूर्वशास् धातोः ल्युट्, आचार्यः कर्ता वर्तते, अतः अत्र स्त्रीप्रत्ययान्तं नास्ति, कृत्, यथा कृदन्तं, यथा गते उदाहरणे कृतिः इति क्तिन् इति स्त्रीप्रत्ययान्तम् आसीत्। अतः शब्दानाम् अनुशासनम् आचार्येण आचार्यस्य वा इत्येवं रीत्या तत्र व्यवह्रियते। सम्यक् इति कश्चन विशेषः अत्र भवति। समीचीनं। ततः एतावानेव विशेषः एतद्वार्तिकद्वये भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते, तस्य च वर्तमाने इति। तस्य इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं। च इति अव्ययपदं भवति, वर्तमाने इति सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र अस्य सूत्रस्य अर्थः कर्तव्यः। ततः पूर्वमत्र किं किम् अनुवर्तते तद् द्रष्टव्यं। षष्ठीशेष इत्यतः षष्ठी इत्यनुवर्तते, अनभिहित इति अधिकारस्तु अस्ति एव।
व्याख्याता कथयति ननु कर्तृकर्मणोः कृते इत्येव सिद्धे किमर्थम् इदमित्यतः न लोकेति मूले पश्यन्तु। अस्तु कथनानन्तरं कथयन् अस्ति मूले अवलोक्यतां सूत्रार्थः वर्तमानार्थस्य तस्य योगे षष्ठी स्यात् इति एवं खलु इति कश्चन विशेषः कथयति न लोकाव्ययनिष्ठा खलुर्तदृणामिति निषेधस्य अपवादः अस्य निषेधस्यायम् अपवादः भवति इति भावः सम्यक् कथयति राज्ञां मतः बुद्धः पूजितो वा इति उदाहरति न लोकाव्ययनिष्ठा इति तु अग्रे पठिष्यते सामान्यः अर्थः गतेषु पाठेषु क्वचित् अस्माभिः चर्चितः भवन्तः जानन्ति अपि अस्तु राज्ञां मतः बुद्धः पूजितो वा तर्हि वर्तमानार्थस्य तस्य योगे षष्ठी तर्हि वर्तमानार्थः क्तप्रत्ययः क्व विहितः वर्तते मतः उदाहरणे मतः इति क्तान्तं वर्तते पूजितः इति क्तान्तं वर्तते अतः प्रकृते तद्योगे राज्ञामिति षष्ठी विभक्तिः अस्ति इति भावः व्याख्याता उदाहरणे प्रकृतिप्रत्ययादिकं नाम क्तप्रत्ययः केन अत्र वर्तमानार्थे अस्ति इति सर्वं बोधयति कथयति मनुधातोः बुधधातोः पूजधातोश्च पूजधातोः अपि क्तप्रत्ययः बुधधातोः अपि क्तप्रत्ययः वर्तते सम्यक् राज्ञां मतः इति एकम् उदाहरणं राज्ञां बुद्धः इति द्वितीयम् उदाहरणं राज्ञां पूजितः इति तृतीयम् उदाहरणम् अत्र भवति इति भावः वर्तमाने क्तप्रत्ययः अत्र वर्तते कथयति पूजधातोश्च मतिबुद्धिपूजार्थेभ्यश्च इति वर्तमाने क्तप्रत्ययः एतेन वर्तमाने क्तप्रत्ययोऽत्र भवति इति भावः कथयति तत्र मतिरिच्छा मतिः नाम इच्छा बुद्धेः पृथग्ग्रहणात् कोऽर्थः कथयति राजकर्तृकवर्तमानेच्छाविषयः राजकर्तृकवर्तमानज्ञानविषयः राजकर्तृकवर्तमानपूजाश्रयः इति क्रमेणार्थनमत्रयाणामपि एवम् अत्र अर्थः अवगन्तव्यः कथयति पूजितः यः सुरासुरैः त्वया ज्ञातो घटः इत्यत्र तु भूते क्तप्रत्ययः बोध्यः नाम तत्र तु भिन्नार्थे प्रत्ययः वर्तते वर्तमानार्थे क्तप्रत्ययः नास्ति इति भावः अग्रे कथयति न च मतिबुद्धिपूजार्थेभ्यश्च इत्यनेन भूतक्तस्य बाधशङ्क्यः एवं खलु तेन तत्र तद्धितेषु इत्यधिकारे तेन नाम तेनैकदिक् चतुर्थाध्यायस्य तृतीयपादस्य 12-शततमं सूत्रं भवति ततः तेन इति अधिकारः भवति उपज्ञाते इति लिङ्गात् उपज्ञाते इति तदेव 15-शततमं सूत्रं भवति तस्मिन्नेव तृतीयपादे चतुर्थाध्यायस्य इति लिङ्गात् तद् अबाधनज्ञापनात् इत्याहुः नाम इति लिङ्गात् नाम वर्तमान तेन भूतक्तस्य बाधो न भवति इत्युच्यते एवं खलु तत्र उपज्ञाते इत्युक्तं खलु इति लिङ्गात् कथयति नाम तत्र कुतः इति चेत् अन्यथा तस्य उपज्ञाते इति वदेत् यदि वर्तमानार्थः एव तत्रापि स्यात् इति नाम तस्य उपज्ञाते इति कथयति परन्तु तत्र किं तेन उपज्ञाते इत्युक्तम् इति लिङ्गम् अस्ति तल्लिङ्गं तद्धितेषु इतोपि स्फुटीभविष्यति अथवा अनयोः द्वयोः सूत्रार्थचर्चा ईषत् क्रियते चेत् विषयः स्फुटतानीयते यद्यपि मूले अत्र अयं विषयः न चर्चितः तथापि सम्बन्धः अस्ति इति कृत्वा उद्ग्रन्थस्थः अयं कश्चन विषयः अत्र चर्चितः सम्यक् ततः अग्रिमं सूत्रम् अधुना पठामः अग्रे सूत्रं वर्तते अधिकरणवाचिनश्च इत्यस्ति तत्र अधिकरणवाचिनः इति षष्ठीविभक्तेः एकवचनान्तं भवति च इति अव्ययपदं भवति तत्र अधिकरणं वक्तीति अधिकरणवाची एवं खलु
तस्य अधिकरणवाचिनः तस्य च वर्तमाने इत्यतः तस्य इत्यनुवर्तते, षष्ठीशेषे इत्यतः षष्ठी इति च अनुवर्तते। सम्यक् कथयति शैतमे तस्य योगे षष्ठीति कथयति शैतमिति शेते उदाहरणं पश्यन्तु। इदमेषाम् आसितं शैतं गतं भुक्तं वा इति। तर्हि अत्र अधिकरणवाची क्तप्रत्ययः वर्तते। शैत आसितं शैतं गतं भुक्तम् इत्यादिषु। इदमेषाम् आसितं यस्मिन् एते उपविष्टाः तदिदं वर्तते, नाम आसनविशेषः। इदमेषां शैतम् अर्थात् शय्या पर्यङ्कविशेषः। इदमेषां गतं यत्र एतैः गतम् इति नाम गतं नाम अधिकरणे एव तत्र क्तप्रत्ययः वर्तते, अधिकरणवाचकः क्तप्रत्ययः। इदमेषां भुक्तं नाम पात्रविशेषः। गतं नाम तत्र यस्मिन् स्थाने एतैः गतं वर्तते इति अर्थः, नाम अधिकरणत्वेन तत्र स्थानविशेषः विवक्ष्यते इति भावः। अस्तु, व्याख्याता किं कथयति पश्यामः। नाम अत्र पश्यन्तु, एतादृश अधिकरणवाचिनः तस्य योगे षष्ठीविभक्तिः भवति इति उक्तम्। शैतमिति शेते अस्मिन्निति शैतम्। शीं स्वप्ने क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यश्च इति एकं सूत्रं भवति। तेन सूत्रेण प्रकृते अधिकरणे क्तप्रत्ययः विधीयते इति भावः। क्तोऽधिकरणे च द्रव्यगतिप्रत्यवसानार्थेभ्यः सर्वेषु अपि एतेषु उदाहरणेषु कथयति। तत्र येषामिति कर्तरिषष्ठी, नाम येषाम् इति कर्तरिषष्ठी विभक्तिः भवति। कथयति नलोकाव्यनिष्ठा कर्तॄणामिति निषेधस्य अपवादः। कथयति भुजेस्तु प्रत्यवसानार्थकत्वात् अधिकरणे क्तप्रत्ययः। इदमेषां भुक्तम् ओदनस्य इत्यत्र तु कर्तृकर्मणोः द्वयोरपि षष्ठी उभयप्राप्तौ इति नियमस्तु न प्रवर्तते। मध्यपवादन्यायेन मध्यपवादाः पूर्वान् विधीन् बाधन्ते न तु उत्तरान् इति खलु उच्यते। कर्तृकर्मणोः इति षष्ठ्याः एव तन्नियमाभ्युपगमात् इत्युच्यते इति एतावान् विशेषः। अधिकरणवाचिनश्च इति सूत्रगतः भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति मलोकाव्ययनिष्ठा खलर्थतृणाम् इत्यस्ति। समीचीनम्। तर्हि तत्र न इति अव्ययपदं भवति। लोकाव्ययनिष्ठा खलर्थतृणाम् इति च षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। व्याख्याता किञ्चित् पदच्छेदं कथयन्नस्ति। येषामिति कथयति ल उ उक अव्ययनिष्ठा खलर्थतृन् येषामित्यर्थः। लश्च उकश्च लश्च उश्च उकश्च अव्ययञ्च निष्ठा च खलर्थाश्च तृञ्च लोकाव्ययनिष्ठा खलर्थतृणः तेषां लोकाव्ययनिष्ठखलर्थतृणः। खलः अर्थः खलर्थः, एवं खलु। तर्हि तदेव नैव खलस्य अर्थः खलर्थः, खलर्थ इव अर्थः येषां ते खलर्थः, एवं तत्र बहुव्रीहि। अतः आहत्य अत्र तदेव बहुव्रीहि गर्भेतरेतरयोगद्वन्द्वसमासो भवति आहत्य इति भावः। मूले किम् उक्तम्? येषां प्रयोगे षष्ठी न स्यात्। एतावता पठितेन बहुविधेन षष्ठीविधानेन एतेषु अस्मिन् सूत्रे लादयः ये परिगणिताः तद्योगे षष्ठीविभक्तिः यदि क्वचित् प्राप्ता भवति सा न भवति इत्युच्यते। सम्यक्।
कथयति उ उक इत्यत्र सवर्णदीर्घे सति ऊकेति भावः। न लोका नाम न ल उ न ल ऊका इत्यस्ति, तत्रापि उ उका इति अस्ति। कथयति ततः ल ऊक इत्यत्र आदुगुणेति आदुगुणे लोकेत् भावः, लोकेति भावः। सम्यक्। ततः लादेशेति। सम्यक्। कथयति अविभक्तिकनिर्देशोऽयं लादेशोदाहरणसूचनं, नाम लादेशस्य उदाहरणस्य सूचनाय अविभक्तिकः निर्देशः एषः कृतः वर्तते। कथयति ल इति लडादीनां सामान्येन ग्रहणम्, एवं खलु इत्यस्ति। अपि च तदेव लादेशः गृह्यते, लडादयः तेषां स्थाने ये आदेशाः उच्यन्ते ते गृह्यन्ते। कथयति तेषां साक्षात् प्रयोगाभावात् तदादेशग्रहणमिति भावः। यतोहि प्रयोगे लडादीनां तु श्रवणं न भवति, तेषां स्थाने ये आदेशाः भवन्ति तेषां श्रवणं भवति खलु। अतः आदेशग्रहणमत्र युक्त्या स्वीक्रियते इति भावः। कुर्वन् कुर्वाणो वा सृष्टिं हरिः। तर्हि कथयति लटश्शदृशानचौ, सूत्रमग्रे पठिष्यते। लटश्शदृशानचावप्रथमा समानाधिकरणे तेन लटः ल अवशिष्यते, तस्य लस्य स्थाने शत्रु आदेशः यदा क्रियते तदा कुर्वन् इति रूपं भवति, शानजादेशः यदि क्रियते तदा कुर्वाणः इति च रूपं भवति इति भावः। सम्यक्। कथयति व्याख्याता इह कर्मणि षष्ठीनिषेधः द्वितीया। कर्म किं? सृष्टिः कर्म वर्तते। अतः तत्र षष्ठीविभक्तिः प्राप्ता भवति वा न वा? कर्तृकर्मणोः कृते इत्यनेनैव खलु। एवं सत्यम्। यतोहि कृदन्तं कुर्वन् कुर्वाणः इति वर्तते। यद्यपि सृष्टिः अपि कृदन्तं वर्तते, परन्तु किं कं प्रति कर्म वर्तते इति द्रष्टव्यं। प्रकृते सृष्टिः करणक्रियां प्रति कर्मरूपा वर्तते। कृदन्तं स्वयं कुर्वन् कुर्वाणः इति पदद्वयं च वर्तते। अतः प्रकृते कर्तृकर्मणोः कृते इत्यनेन सृष्टेः हरि इति न भवति, परन्तु सृष्टिं हरि इत्येव भवति इति भावः। कुतः? लादेशयोगः वर्तते। लादेशः च कुर्वन् इत्यत्र शत्रु वर्तते, कुर्वाणः इत्यत्र च शानचिति वर्तते इति भावः। सम्यक्। आम्, तत्र उच्यते इह कर्मणि षष्ठीनिषेधः द्वितीया। उक्तमेव। इदानीम् उ लानन्तरम् उ इति छेदः अस्ति खलु इत्युक्तं खलु। उ सन्दर्भे कथयति तदुदाहरणसूचनमिदं, नाम उ इत्यस्य उदाहरणं सूच्यते इति भावः। कथयति उ इत्यनेन कृतः विशेषणात् तदन्तविधिः, नाम उप्रत्ययान्तस्य उदाहरणमिदं। यतोहि कृति प्रत्ययः वर्तते, ततः उ इति प्रत्ययान्तस्य उदाहरणम् उच्यते इति भावः। किं कथयति? हरिं दिदृक्षुः इति कथयति दृशेः सन्नन्तात्, दृशधातोः सन् प्रत्ययः भवति, दृशसा सनाशंसभिक्षुः इति उप्रत्ययः कृत् धातोः द्वित्वादिकं भवति, अभ्यासकार्यं भवति। दिदृक्ष उ सनाशंसभिक्षुः इत्यनेन उप्रत्ययः विधीयते। दिदृक्षु इति शब्दः सिद्धः भवति। कथयति व्यवदेशिवत्वेन उकारान्तोऽयं कृत् इति। नाम उ इति कृत् स्वयं व्यवदेशिवद्भावेन कृदन्तत्वं भजते इति। दिदृक्षु इति कृदन्तं पदं वर्तते। सम्यक्। तर्हि एतद्योगे अपि कर्तृकर्मणोः कृते इत्यनेन हरिकर्मणि द्वितीया षष्ठीविभक्तिः प्राप्ता भवति, परन्तु न लोकाव्यनिष्ठा खलु तत्राम इत्यनेन सा षष्ठी निषिध्यते। हरिकर्मकदर्शनेच्छावान् इत्यर्थः इति भवति। सम्यक्। अत्र उदाहरणान्तरम् अपि वर्तते, तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 34 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवतु।